अथ अष्टमं दशकम् एवं तावत् प्राकृतप्रक्षयन्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्मा ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिञ्चक्रे पूर्वकल्पोपमानाम् सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्च रजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीयसमं समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् पुनरहर्मुखकृत्यतुल्याम् सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राभ्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः पञ्चाशदब्दमधुना स्ववयोर्धरूपमेकं परार्धमतिवृत्त्यै वर्तते सौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलील्ये जगन्ति च त्वज्जठरं समीयुः तदेदमे कार्णवमास विश्वम् तवैव वेषे फणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रापरिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशता किलादौ त्वया प्रसुप्त परिसुप्त शक्ति व्रजेन तत्राखिल चतुर्युगाणां च सहस्रमेवम् त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथम प्रबुद्ध प्राबोधय त्वाम् किल विश्वनाथ विबुध्य च त्वम् जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तः विश्वेषु ददाथ दृष्टिं ततस्त्वदीया दयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मं निलीननिःशेषपदार्थमाला सङ्क्षेपरूपं मुकुलयमानम् तदेतदम्भोरुह कुड्मलन्ते कले बरात्तोयपथे प्ररूढं बहिर्निरीतं परितः स्फुरद्भिः स्वधामविध्वान्तमलं न्यकृन्तत् सम्फुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे स पद्मजन्म विधिरा विधिराविरासीत् स्वयं प्रबुद्धाखिलवेदराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालय विष्णु श्रीहरये नमः